स्थितजानकी परिलसत्कोदण्डदण्डं दंड़ करे चक्रं चोर्ध्वकरेण बाहुयुगले शङ्खं शरं दक्षिणे बिभ्राणां जलजातपत्रनयनं भद्राद्रिमूर्धस्थितं केयूरादिविभूषितं रघुपतिं। सौमित्रियुक्तं भजे श्रीमच्चन्दनचर्चितोन्नतकुचव्यालोलमालाङ्कितां ताटङ्कद्युतिसत्कपोलयुगलां पीताम्बरालङ्कृतां काञ्चीकङ्कणहारनूपुरलस कल्याणदामान्वितां श्रीवामाङ्कगतां सरोरुहकरां सीतामृगाक्षीं भजे विभुजं स्वर्णवपुषं पद्मपत्रनिभेषणं धनुर्बाणधरं धीरं रामानुजमहं भजे कौसल्या सुप्रजा रामा पूर्वा सञ्ज्ञा प्रवर्तते उत्तिष्ठ नरशार्दूला कर्तव्यं दैवमाह्निकम् उत्तिष्ठोत्तिष्ठ गोविन्द उत्तिष्ठ गरुडध्वजा उत्तिष्ठ कमला कान्ता त्रैलोक्यं मङ्गलं कुरु वन्दे श्रीरघुनन्दनं जनकजा नेत्रासिताम्भोरुहम् प्रालेयाम्बुमनल्पमञ्जुलगुणं पद्मासनोद्भासिनं चक्राब्जेषु शराशनानि हस्तारविन्दोत्तमैः श्रीमन्मारुतिपूजिताघ्रियुगलं भद्राद्रिचिन्तामणिं श्रीरामचन्द्रवरकौमुदिभक्तलोका कल्पाख्यवल्लरिविनं व्रजनैकबन्धो कारुण्यपूरपरिपूरितसत्कटाक्षे भद्राद्रिनाथ दयिते तव सुप्रभातम् अम्लानभक्तिकुसुमा मलिना प्रदीपाः सौधाञ्जयत्य विरला गुरुधूमराजिः नाकं सृशन्ति धरणि सुरवेदनादाः भद्राद्रिशेखरविभो तव सुप्रभातं सान्द्रोडुरम्य विभाति राजा दीनो यदा गतवसुर्मलिनान्तरङ्गः दैन्यं गता कुमुदुनी प्रियविप्रयोगात् भद्रादृशेखरविभो तव पूर्वादिपीठ मदितिष्ठति भानुबिम्बम् गाढं प्रीयातिमिरं ककुभप्रसन्नाः त्वत्साङ्गतं खगरुतैः कदयन्ति मध्रौ

भद्रादृशेखर विभो तव सुप्रभातम् प्रालेयबिन्दुनिकरा नवपल्लवेषु बिम्बाधरे स्मितरुचिं तव संवदन्ति आयान्ति चक्रमिथुनानि गृहस्थभावं भद्रादृशेखर विभो तव सुप्रभातम् आनेतुमास्य पवनं तव सत्सुगन्धी माल्यानि जाति कुसुमानि सरोरुहाणि आमर्दयं सुरभिगन्धमहोऽभिवाति भद्राद्रिशेखरविभो तव सुप्रभातम् गोपीकदाकलितमन्दनरम्यनादाः गोपालवेणुनिनदेन समं प्रवृत्ताः धुन्वन्तिहं समिधुनानि तुषारपक्षान् भद्राद्रिशेखरविभो तव सुप्रभातम् तम्भेरमा उभयपक्षविनीतनिद्राः कर्षन्ति ते कलितघीकृतिशृङ्खलानि वाहामुखोष्ममलिनीकृतसैन्धवांसाः भद्रादृशेखरविभो तव सुप्रभातम् श्रीवन्दिनस्तव पटन्ति च मञ्जुकण्ठैः मन्द्रं नदन्ति मुरुजा शुभशङ्खनादैः भद्रादृशेखरविभो तव सुप्रभातम् केतनरधारवयो महेशाः शुद्धोक्षवाहनगता बसवोऽपि सिद्धाः द्वारे वसन्ति तमदर्शनलालसास्ते भद्राद्रिशेखरविभो तव सुप्रभातम् चक्राङ्गवाहविधिरेषु सुरेश्वरोऽयं देवर्षिभिर्मुनिगणैः सह लोकपालैः रत्नोपदाञ्जलिभरोऽभिमुखं समास्ते भद्राद्रिशेखरविभो तव सुप्रभातम् दातुं भवान् विविध गोधनरत्नपूगान् आलोकनाय मुकुरादिसुभार्दपुञ्जान् आदाय देहलितले त्रिदशा निषण्णाः भद्रादृशेखरविभो तव सुप्रभातम् गोदावरी विमलवारिसमुद्भवानि निर्हारि पुष्पविसराणि मुदाहरन्तः शुश्रूषया तव बुधाः प्रतिपालयन्ति भद्रात्रिशेखरविभो तव सुप्रभातम् ेलालभङ्गवरकुङ्कुमकेसराज्यैः पुन्नागनागतुलसी वकुलादिपुष्पैः नीता सुतीर्थकलशाभिषेचनाय भद्रादृशेखरविभो तव सुप्रभातम् कस्तूरिकासुरभिचन्दनपद्ममालाः पीताम्बरं च तडिलाभमनल्पमूल्यं सज्जीकृतानि रघुनायकमञ्जुलानि भद्राद्रिशेखरविभो तव सुप्रभातम् केयूरकङ्कणकलापकिरीटदेवा चन्दाङ्गुलीयकमुखानवरत्नभूषाः राजन्ति तावकपुरो रविकान्तिकान्ताः भद्राद्रिशेखरविभो तव सुप्रभातम् गोदावरीसलिलसम्प्लवनिर्मलाङ्गाः दीप्तोर्ध्वपुण्ड्रतुलसीनलिना क्षमालाः श्रीवैष्णवास्तव पठन्ति विबोधगाधाः भद्राद्रिशेखर विभो तव सुप्रभातम् स्वर्लोकवारवनिता सुरलोकतोमी रम्भादयो विमलमङ्गलकुम्भदीपैः सङ्गीभवन्ति भवदङ्गणपूर्वभागे भद्रादृशेखरविभो तव सुप्रभातम् सीताप्रबालसुमनोहरपाणियुग्मा संवाहितात्मपदपङ्कज पद्मनेत्रा सौमित्रिसादरसमर्पितसौम्यशीया भद्राद्रिशेखरविभो तव सुप्रभातम् श्रीशेषतल्पशरणागतरक्षकार्क वंशे निशाचरमधाय कृतावतार पादेव्य भद्राद्रिशेखर भद्राद्रिशेखरविभो तव पाठी न कुव्यावतार भृगुनन्दनराघवेन्द्र तालङ्ककृष्णयवनान्तकबुद्धरूपा भद्राद्रिशेखरविभो तव सुप्रभातम् ब्रह्मादि स्तव पादभक्ता सम्पुल्लतामरसभासुरलोचनाद्यैः आनन्दयश्वरिपुषोदनचापधारिल् विभो तव सुप्रभातं तल्पं विहाय कृपया वरभद्रपीठम् आस्ताय पूजनमशेषमिदं गृहीत्वा भक्ता न शेषभुवनानि च पालयस्व भद्राद्रिशेखरविभो तव सुप्रभातं कुन्दसुन्दरदन्तपङ्क्तिविभासमानमुखाम्बुजम् नीलनीरदकाय शोभितजालकीतटदुज्ज्वलम् शङ्खचक्रशराशनेषु विराजमानकराम्बुजौ भद्रभूधरशेखरं प्रणमामि रामसुधाकरम् अव्यसम्भव मेरुनन्दनभद्रतापसमानसाब्ज नम्रभक्तजनेष्टदायक नम्रभक्तजनेष्टदायकपद्मपीठसमास्थितौ गौतमी क्षणलालसं प्रणमामि भीतभानुतनुभवार्तिनिवारणातिविशारदम् पादनम्रविभीषणाहितवैरिराजविभूतिकं भीमरावणमत्तवारण सिंहमुत्तमविक्रमं भद्रभूधरशेखरं प्रणमामि रामसुधाकरम् घोरसंस्कृति दुस्तराम्बुदि योगिवृन्दमनोरविन्दसुखेसरोज्ज्वलषट्पदं भक्तलोकविलोचनामृतवर्तिकायितविग्रहौ भद्रभूधरशेखरं प्रणमामि रामसुधाकरं भूसुता चिररोचिषं वरसत्पदैकविहारिणम् तापनाश न दीक्षितं नत चातकावलिरक्षकं चित्रचापकृपाम्बुमण्डलनीलविग्रहभासुरौ भद्रभूधरशेखरं प्रणमामि रामपयोधरं प्रणमामि रामपयोधरं प्रणमामि रामपयोधरम् इति भद्राद्रिराम सुप्रभातस्तोत्रं सम्पूर्णम्